संगोष्ठ्यां जाता ततः परं नव तत्राध्यक्षाणां वक्तव्यम् अस्माभिः एतस्यां संगोष्ठ्यां श्रुतम्। उद्घाटनावसरे तत्र मुख्यातिथेः विशिष्टातिथेः बीजभाषणं कुञ्चिकाभाषणं विशिष्टभाषणम् आध्यक्ष्यं सर्वं श्रुतं। तर्हि इदानीं किं श्रोतव्यमस्ति? कदाचित् एवम् अस्माकं मनसि मनीषा भवति अथवा मनसि कदाचित् विचारः आगच्छति, एवं पुनः इदानीं किम् अवशिष्यते? अतः तत्र भगवत्पादाः शंकराचार्याः भाष्ये वदन्ति नवै मंत्राणां विदुषां जामिता अस्ति। अतः विदुषां यानि व्याख्यानानि भवन्ति तेषां यः ज्ञानरसः वर्तते तस्य ज्ञानरसस्य यावत् पर्यन्तम् इत्युक्ते पुनः पुनः अस्माभिः श्रवणं क्रियते तदानीमपि वस्तुतः जामिता नायाति। अतः ये वेदाध्यापकाः सन्ति प्रातः आरभ्य सायं पर्यन्तं वेदपारायणम् एकस्य एव मन्त्रस्य पारायणं कुर्वन्ति तदापि तत्र जामिता नास्ति। तद्वदेव वस्तुतः विदुषां यानि ज्ञानसत्राणि भवन्ति यानि व्याख्यानानि भवन्ति तत्र कदापि जामिता नायाति। अत एव यः विषयः एकवारं श्रुतः भवति तद्विषये पुनः श्रवणस्य इच्छा भवति। अत एव अर्जुनः अपि भगवद्गीतायां भगवतः कृते वदति भूयः कथयः तृप्तिरिति शृण्वतो नास्ति मे मृतम्। अतः पुनः कथय, यत् तत्त्वं भवता उक्तमस्ति तत् पुनः कथय इति सः प्रार्थयति। तद्वदेव अत्र ये विद्वांसः समागताः वर्तन्ते तेषां मुखात् पुनः पुनः तत्त्वश्रवणस्य अस्माकं मनीषा भवति, अस्माकम् इच्छा भवति। अतः पुनरेकवारम् अहम् अत्र ये मुख्यातिथित्वेन समागताः वर्तन्ते आचार्याः डॉक्टर रवीन्द्र कुमार खांडवाला महाभागाः, तान् अहं सम्प्रार्थये एतस्मिन् अवसरे भवन्तः प्रासङ्गिकम् उद्बोधनम् अस्ति तदस्माकं पुरतः भवन्तः प्रस्तुवन्तु। तेन च सर्वेपि छात्राः उपस्थिताः लाभान्विताः भविष्यन्ति। डॉक्टर रवीन्द्र कुमार खांडवाला वर्याः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। ओम श्री गुरु गंगेश्वराय नमो नमः। बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः। प्रबलतमसे तत्संहारे धराय नमो नमः। जनसुखकृते सत्त्वकृतो मृडाय नमो नमः। प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। असति गिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवर्षाखा लेखनी पत्रमूर्ति लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानाम् ईशपारं न याति। तदपि तव गुणानाम् ईशपारं न याति। सभी को नमस्कार। सोमनाथ संस्कृत विश्वविद्यालय एवं भारतीय दार्शनिक अनुसंधान परिषद के संयुक्त तत्वावधान में ये त्रिदिवसीय संगोष्ठी का समापन होने जा रहा है। और जैसे कहा गया कि इसका विषय अत्यंत ही व्यापक है। शैव धर्म एवं दर्शन का अवधारणात्मक मानचित्र यहाँ पर रखने का प्रयास सभी वक्ताओं ने किया। सभी सत्राध्यक्ष एवं जो कुछ भी चर्चा परामर्श में जुड़े उन सभी ने ये मानचित्र प्रस्तुत करने का अपने अपने रूप से प्रयास किया। शिव को मित्र हम मान नहीं सकते। किसी भी शास्त्र से लेकर हमने इतने 3 दिनों में आप सबने सुना है कि जैसे संयोजक महोदय ने बताया और
कि यहाँ पर 11 सत्र हुए तो जैसे कहा जाता है सर कि ये संयोग है या प्रयोग है, क्योंकि एकादश रुद्र है तो रुद्र की संख्या भी एकादश है और गगन के साथ यहाँ पर एकादश सत्र का ही संयोग बना है। ये शिव की ही अनुकंपा है, शिव का ही अनुग्रह है कि इस विषय को लेकर इतनी गंभीरता से आप सब ने ये जो भगीरथ कार्य किया है कि इतने व्यापक विषय को 3 दिनों में वैविध्यपूर्ण विषयों के साथ रखा गया। मैं इस यशस्वी विश्वविद्यालय के यशस्वी कुलपति महोदय जी को धन्यवाद देता हूँ, उनके चरणों में प्रणाम करते हुए उनको साधुवाद देता हूँ कि आपकी अध्यक्षता में यहाँ के सभी अध्यापक और छात्र ऐसे उत्तम विषयों पर इतना सघन कार्य करने के लिए तत्पर बने। मित्रों, इस यूनिवर्सिटी को यूजीसी के नेट एक्रेडिटेशन से A+ का जो स्थान मिला है वो ऐसे ही नहीं मिला। इस प्रकार के इसके पूर्व इन सभी अध्यापकों एवं छात्रों के और मनीषी दार्शनिक ऐसे कुलपति क्योंकि दृष्टि से ये संभव बना है, उनके समूह कार्य से ये संभव बना है। और इसीलिए आज हम देखते रहते हैं सोशल मीडिया पर कि 2-3 दिन गए नहीं क्या एक पोस्ट आ गई कि आज ये है, आज ये कार्यशाला है, आज NSS विभाग ने ये किया, योग विभाग ने ये किया, व्याकरण विभाग का ये कार्यक्रम हुआ, दर्शन विभाग से ये चल रहा है, ऑनलाइन कार्यक्रम हो रहे हैं, ऑफलाइन कार्यक्रम हो रहा है। अभी अभी थोड़े दिन पूर्व सहारनपुर में स्वामीनारायण मंदिर के परिसर में बहुत बढ़िया एक उत्तमोत्तम परिषद वहाँ पर भी हो गई, जिसमें जाने का अवसर भी प्राप्त हुआ। वहाँ पर सभी शोध छात्रों को सुनने का अवसर भी प्राप्त हुआ। तो इस कैंपस के अतिरिक्त भी यह विश्वविद्यालय जो है वो अपने साथ जुड़ी हुई संस्थाओं के साथ जाकर भी वहाँ पर उत्तम कार्य कर रही है। और इसी का ये सब जो हो रहा है वो सिर्फ ग्रेड लेने के लिए नहीं हो रहा है, क्योंकि ये जो हमारा संस्कृत विषय है वो सिर्फ स्वार्थ परायण नहीं। जैसे आज के जो समापन में आज का जो ये परिसंवाद का विषय है वो सिर्फ स्वार्थ के लिए नहीं है, इसके साथ इहलोक परलोक और समाज और सभी विद्यार्थियों का हित भी जुड़ा हुआ है। क्योंकि आज अब देखिए कि शिव तत्व पर साहित्य में शिव, व्याकरण के साथ उनका संबंध, दर्शन के साथ उनका संबंध, कला, संस्कृति, इतिहास, अभिलेख विद्या, इतने सारे पहलुओं के साथ शैव धर्म और दर्शन की बात यहाँ पर की गई है। तो एक साथ आपको ये कहाँ मिलेगा? तो यही इस परिसंवाद की फलश्रुति है कि एक मानो एक लघु विश्वकोश जैसा काम इन 3 दिनों में यहाँ पर हुआ है। इसके लिए मैं कुलपति महोदय इस पूरी टीम को धन्यवाद देता हूँ आप सभी की ओर से। और आगे इस विश्वविद्यालय की विशेषता का उल्लेख करना जरूरी है कि ये 2 चीजों में विश्वास रखता है कि स्वाध्यायान मा प्रमदा, स्वाध्याय में प्रमाद नहीं करना है। साथ साथ मैं इतने सालों से यहाँ पर आता रहता हूँ और अनुभूति करता हूँ कि स्वाध्याय के साथ प्रवचनाभ्याम न प्रमदित, प्रवचनों में भी प्रमाद नहीं हो रहा है। तो
और इतने सारे वैविध्य विषय पर यहाँ पर निरंतर ऐसे परिसंवाद, संगोष्ठी, कार्यशालाएं, इसके साथ साथ पैरेलल ही भारतीय भाषा अनुवाद कार्यशाला भी चल रही है। और अभी थोड़े ही दिनों के बाद यहाँ पर पदवीदान समारोह होने जा रहे हैं। तात्पर्य यह है कि ये लोग कितने कितने कार्यक्रमों में व्यस्त होंगे, फिर भी एक भी कार्यक्रम में गुणवत्ता की कमी नहीं आई। इसके लिए सभी के लिए मैं श्रोता जनों से विनती कहूँगा कि तालीमात से इनका अभिवादन किया जाए। और संख्या की बात हुई तो मैं कहना चाहूँगा कि गुजराती में कहा जाता है कि सीना टोला नाम तो भले ही किसी सत्र में कम संख्या रही, लेकिन गुणवत्तापूर्ण संख्या है। श्रोता भी इतने गुणवत्तापूर्ण बैठे थे कि जो सामने वाला वक्ता कह रहा है उसको अच्छी तरह से वो आत्मसात कर रहा है, सुन रहा है, या उसे झेल नहीं रहा है ना, उसको पा रहा है, उसमें से कुछ वो लेके जाने की सोच रहा है। और ऐसे ही चयनित परिसंवाद में चयनित शोध आलेख के वक्ताओं को भी निमंत्रित किया गया कि जिन्होंने अत्यंत ही परिश्रम पूर्ण, सघन अभ्यासपूर्ण अपने शोध पत्र प्रस्तुत किए। तो दोनों ओर से ये उल्लेखनीय है, अभिनंदनीय है। व्यवस्थापन की तो क्या बात की जाए, इसके लिए इस विश्वविद्यालय का कोई तोड़ नहीं है। वो एक अनूठी है ये विश्वविद्यालय की परंपरा कि यहाँ पर जो व्यवस्थापन है वो टॉप टू बॉटम एकदम नीट अच्छी तरह से यहाँ पर सब व्यवस्था हुई है। वो चाहे भोजन की हो या मतलब सुसंकलन कहीं देखना हो तो आपको इस विश्वविद्यालय में एक बार जो ऐसे कार्यक्रमों में भाग लेना चाहिए। तो संकलन समिति को भी अंत में मैं अपना ये कर्तव्य समझता हूँ कि यहाँ की टीम इतना उत्साह से काम करती है कि मुझे कभी भी छोटी नोटिस में भी अगर कुछ कर्तव्य करने के लिए कहा गया हो तो मैं तत्पर रहता हूँ, क्योंकि यहाँ का ध्येय वाक्य है पूर्णता गौरवाय। तो जब भी मुझे छोटी नोटिस में भी कोई कर्तव्य करने के लिए सूचना दी गई तो मैं उसको मेरा सौभाग्य मानता हूँ, भगवान सोमनाथ का अनुग्रह मानता हूँ कि मुझे उस लायक आप लोगों ने समझा और ये इतना उत्तम स्थान देने का अवसर प्रदान किया। अंत में मैं ये कहना चाहूँगा कि यहाँ पर 3 दिनों में जो शोध पत्र प्रस्तुत किए गए उसमें और अच्छे विद्वानों को भी आमंत्रित करके उनका पुस्तक यूनिवर्सिटी के द्वारा पुस्तक रूप में ये शोध पत्र का प्रकाशन आगे चलकर हो, ऐसा मेरा नम्र मंतव्य है। तो आप सभी को पुनः धन्यवाद। और शिव तत्व हम सब में है, व्यापक है, उसका प्रभाव भी व्यापक रहा है। मेरे शोध पत्र का भी यही विषय मैंने इसीलिए रखा था कि शैव धर्म का व्यापक प्रभाव गुजरात और पूरे भारत और भारत की सीमाओं से भी आगे कितना रहा है, उसकी अनुभूति हमें निरंतर ऐसे कार्यक्रमों से होती रहेगी। इतना कहकर मैं अपने वाणी को विराम देता हूँ। धन्यवाद समादरणीय डॉक्टर रवींद्र कुमार खंडवाला वर्या का। भवतां
प्रसंगोचितं यद् उद्बोधितमासीत् तद् वस्तुतः यथा विद्वद्भिः उच्यते इष्टमिति विदुषां लोके समासव्यासभाषणम्। अतः यथा कालं यथावकाशं भवद्भिः अत्यन्तं संक्षेपेण किन्तु समग्र संगोष्ठ्याः यः केन्द्रविषयः आसीत् अपि च यः विस्तारः या व्यापृतिः आसीत् तद्विषयम् अधिकृत्य भवद्भिः अत्यन्तं प्रासङ्गिकम् उद्बोधनं दत्तम्। अतः तदर्थं तत्र भवतः प्रति अहं कार्तज्ञं विनिवेदयामि। इदानीम् अवसरः वर्तते एतस्य सत्रस्य आध्यक्ष्यं ये निर्वहन्तः सन्ति अस्माकं माननीयः कुलपतिवर्यः प्रोफेसर सुकान्त कुमार सेनापति वर्याः तेषाम् उद्बोधनस्य अहं तान् सादरं सप्रणतिपूर्वकम् अनुरोधे। जय सोमनाथ। सभा सरस्वती वंदे। परम आदरणीय अस्य ज्ञानयज्ञस्य संपूर्ति समारोहे मुख्य अतिथिरूपेण विराजमानाः दार्शनिकाः अलङ्कारिकाः अत्यन्त भारतीय तत्व गवेषकाः आचार्याः रवीन्द्र खांडवाल महोदयाः एवमेव अस्माकं विश्वविद्यालयस्य अनुस्नातक विभागस्य आचार्याः अध्यक्षाः आचार्य विनोद कुमार झा महोदयाः विश्वविद्यालय संलग्न महाविद्यालयस्य विद्वत् कुलभूषणाः आचार्याः आचार्य नरेन्द्र पांड्या महोदयाः न्यायविद्या विभूषिता विद्या विभूषिता अस्माकं विश्वविद्यालयस्य प्राध्यापिका श्री डॉक्टर उमा महेश्वरी जी एवमेव अस्य कार्यक्रमस्य मुख्य संयोजकः बहुविध प्रतिभायाः यः समन्वितरूपः यस्य तादृशः आचार्य जानकीशरण महोदयः अस्मिन् सभागृहे विराजमानाः अस्माकं विश्वविद्यालयस्य पूर्वकुलपतयः अलङ्कारिक मूर्धन्याः आचार्य ललित महोदयाः विविधेभ्यः प्रान्तेभ्यः समागताः विद्वत् सर्वजाः संस्कृतकुलभूषणाः सर्वेपि अध्यापकमित्राणि अध्यापिका भगिन्यश्च पुनः तस्मिन् ज्ञानयज्ञे दिनत्रयं ये अत्र आहुतिप्रदानं कृतवन्तः तादृशाः सर्वेपि छात्राः समापने कार्यं सम्पत्ति न भवति आरम्भो भवति कार्यस्य अयम् आरम्भः इत्येव अस्माभिः चिन्तनीयम्। खांडवाल महोदय उक्तम् अस्यां संगोष्ठ्यां यानि उत्तमोत्तमपत्राणि प्रस्तुतानि तेषां प्रकाशनं भवेत्। तत् धर्म एव तत् प्रकाशनीयमेव। परन्तु यदा जानकी महोदयेन उक्तम् इदं गन्तव्यस्थानं नास्ति यात्रा। अतः यात्रा कदाचित् विषादतः यात्रा आरभ्येत प्रसादपर्यन्तं यात्रा करणीया। इदमस्ति प्रसादक्षेत्रम्। अयमस्ति विश्वविद्यालयः प्रसादस्वरूपः। तस्य भगवतः देवादिदेवस्य भूतवाहनस्य सोमनाथः। अतः अस्मिन् विश्वविद्यालये भवन्तः ये यात्रा विषादं स्वीकृत्य अत्र प्रसादरूपेण मत्वा अत्र दिनत्रयं स्थित्वा स्वकीयम् अनुसन्धानात्मक नवनव उन्मेषशालिनी प्रतिभासम्पन्नं पत्रं प्रस्तुतवन्तः। तेभ्यः सर्वेभ्यः अहं विश्वविद्यालयपक्षतः हार्दं कार्तज्ञम् अभिनन्दनं च ज्ञापयामि। यतोहि भवताम् उपस्थितिं विना कार्यक्रमोऽयं सफलो न भवति। अयं कार्यक्रमः ऐदं प्राथम्येन
भारतीय दार्शनिक अनुसंधान परिषदः आस्तिकसहयोगेन अस्मिन् विश्वविद्यालये आयोजितः। अतः अयं प्रथमकार्यक्रमः। यदि प्रथमकार्यक्रमः उत्तमः न भवति तर्हि प्रभावः सन्देशस्य उत्तमः न भवति। अतः फस्ट् इम्प्रेशन् लास्ट् लङ्ग् इति यथा उच्यते। परन्तु एतत् सर्वं कथं सम्भवति? केवलं शैक्षणिकपक्षं स्वीकृत्य गुणवत्तां सम्पादनीय इति एकः पक्षः। अपरपक्षः प्रबन्धनपक्षः, मैनेज्मेंट। अत्रापि मैनेज्मेंट इत्यस्य मूलसूत्ररूपेण सूत्रधाररूपेण वर्तते अस्माकं प्रिय मित्रम् अस्य विश्वविद्यालयस्य एव कुलसचिवः वर्तते। सः भवति डॉक्टर दशरथ जाधव महोदय। यतोहि वयं तु केवलम् आरक्षामः शृण्मः, परन्तु अन्तःस्थित्वा बैक्डोर् मध्ये कः श्रमं करोति, कः प्रबन्धनं करोति इत्युक्ते कुलसचिवः। अतः तस्यापि अत्र समान एव श्रेयः वर्तते इति अवश्यम् अस्माभिः तस्मै कृतज्ञताः ज्ञापनीयाः। अनन्तरं ये विद्वांसः आगताः ते काकताळीयन्यायेन स्थालीकुलाकन्यायेन च काकताळीयन्यायेन उपस्थितः सत्रेषु, स्थालीकुलाकन्यायेन श्रुतम्। उभयोरपि मम कृते एक से बढ़कर एक इत्येव अनुभवः जातः। नाम एकम् अतिरिच्य अन्यः। अहं गतदिने अन्वार महोदयस्य सत्रे मध्ये खलुगैव प्रविष्टः। तदा श्रुतवान् पञ्चविदुषः पत्रम्, उत्तमोत्तमपत्राणि श्रुतानि। एवमेव पुनः संयोजकद्वारापि मम कृते फीड्ब्याक् आसीत्, सर्वाणि पत्राणि अत्यन्त उत्तमतया प्रवृत्तानि। अतः इतः परं किम् अपेक्षते? अपेक्षते भगवतः अनुग्रहः। भवतां स्नेहभावः तु लब्धः। शैक्षणिकगुणवत्तादृष्ट्या अस्माभिः यत् करणीयं कृतं, परन्तु अयं च यः स्नेहभावः सः तात्कालिकः न स्यात्। सः स्नेहभावः सार्वकालिकः भवेत्। विश्वविद्यालयस्य कृते, संस्कृतमातुः कृते, अस्माकं कृते। अतः सर्वेषां भवताम् अयं स्नेहभावः सततं विलसतु अस्मिन् विश्वविद्यालये इति मम कामना वर्तते। अपि च अत्र प्रतिस्पन्दं दत्तवन्तः भगिनी माधवी, डॉक्टर माधवी उपाध्याय महोदय, तत्र मित्रं कार्तिक महोदय केवलं प्रतिनिधिरूपेण प्रतिस्पन्दनं कृतवन्तः। मम अत्र एकं निवेदनम्, उभयभ्यामपि न्यूनता न उक्ता। क्या कमी है जब तक नहीं बोलेंगे उस प्रतिस्पंद को मैं प्रामाणिक नहीं मानूंगा। ये मेरा स्वभाव है। जो कमी है आप बोलेंगे तो हम सुधारेंगे आगे, शैक्षणिक क्षेत्र में हो, व्यवस्था के क्षेत्र में हो, क्योंकि ये सपना है। समीक्षा चाहिए जरूर, समीक्षा होगा तो सुधार होगा। इसलिए मैं ऐसे प्रयास में बोल रहा हूँ। फिर भी ये वैसे अंश है, जब कभी प्रतिस्पंद हमको बोलना चाहते, मैं तो पता जहाँ कमी है वो भी बताता हूँ, जो अच्छा है वो भी बोलता हूँ। लेकिन अभी हम लोग को एक ही पक्ष सुनने मिला, जो मुझे रजिस्टर साहब को या साइंटिस्ट को या जो हमारा टीम है उसको केवल कृतज्ञता मिली। वो तो चाहिए, व्यवहार पक्ष है, लेकिन इसके साथ साथ मित्र दृष्टिया भी समीक्षा सात्विक भाव है। अतः तदपि अग्रे वयम् इच्छामः कार्यक्रमे। अत्र अन्यथा चिन्तनस्य आवश्यकता एव न, तेन गुणवत्तायाः वर्धनं भविष्यति अग्रे। अनन्तरं संगोष्ठी शैवतत्त्वं स्वीकृत्य, शैवदर्शनं, शैवधर्मं स्वीकृत्य जातम्। अस्य अन्यदपि उद्देश्यं वर्तते। इहलौकिक-पारलौकिक उद्देश्यद्वयं तु निहितमेव अस्ति। तत्र शैक्षणिकदृष्ट्या इदानीं प्रायः वेद, पुराण, उपनिषत्सु, साहित्यादि व्याकरणशास्त्रेषु भगवतः शिवस्य स्वरूपविषये भवन्तः पत्रवाचनं कृतवन्तः एव। परन्तु तत्र आधुनिकदृष्ट्यापि अस्माभिः चिन्तनीयम्, अनुसन्धानं करणीयम्। एतद् कार्यमस्ति अस्माकं छात्राः।
कुतः इत्युक्ते अत्र शोधसम्भावना रिसर्च् पॉसिबिलिटी क्या है इति अवश्यम् अस्माकं जिज्ञासुभिः नित्यवर्तिष्णुभिः छात्रैः चिन्तनीयं वर्तते। अतः प्रियछात्राः भवन्तः ये शोधकर्मणि सन्ति अथवा शोधचिकीर्षकाः सन्ति अग्रे करिष्यन्ति कर्तुम् इच्छन्ति ते सर्वेपि एतस्मिन् विषये पुनः पुनः मन्थनं कुर्वन्तु। अत्र आधुनिकदृष्ट्या शोधकार्यं किं भवितुमर्हति अस्मिन् विषये अखण्डभारतं स्वीकृत्य कथमस्य समन्वयं कर्तुं शक्यते, विकसितभारतं कथं स्वीकृत्य कथं शैवधर्मस्य समन्वयः भवितुमर्हति इत्यादि विषये अपि चिन्तनीयं। तत् विचिन्त्य अनुसन्धानकर्मणि निरतः वयं प्रकाशने आनयामः इति एतत् भावीयः फ्यूचर् प्रोजेक्शन् छात्राणां कृते अनुसन्धानरूपेण यस्मिन् आधुनिकदृष्ट्या अनुसन्धानं भवेत् तेन इतोपि वदन्ति खलु सोनेटे सुहागा इतोपि अतिशयता अस्माकं वाङ्मयस्य कथम् अस्ति इति तदा प्रकाशितं भवति। अहम् अधिकं न वदामि, यतो अन्यः कार्यक्रमः अस्ति, उमाभगिनी कुपिता भविष्यति। सद्यः एव अस्ति तत्र कार्यशालायाः समापनं। एतावत्पर्यन्तम् एतदेव मम निवेदनं छात्राणां कृते। पठनं कदापि समाप्तं न भवति। स्वाध्यायस्य अन्तिमा तिथिः नास्ति, यथा सत्रस्य अन्तिमा तिथिः तथा नास्ति। यावज्जीवम् अधीते युक्तः, यावज्जीवम् अध्ययनं करणीयम्। अतः तदेव करणीयम् यस्मिन् क्षेत्रे भवतां यस्य अनुग्रहेण पुंसाम् अद्वैतवासना ईश्वरानुग्रहेण इति वाचस्पतिमिश्रः कथयति। अत्र सोमनाथ संस्कृतविश्वविद्यालये छात्राणि अध्येतुं ये छात्राः आगताः तेषां तु ईश्वर अनुग्रहः तेषाम् उपरि अस्ति, भगवतः सोमनाथस्य अनुग्रहः अस्ति एव। अतः तस्य अनुग्रहस्य आदरः अस्माभिः करणीयः वर्तते। एतदुक्त्वा पुनः भवतः सर्वानपि अभिनन्द्य अभिवन्द्य विरमामि विस्तरात्। जयतु भारतं, जयतु शिवदत्तम्। धन्यवादाः माननीयः कुलपतिवर्यः। भवद्भिः सत्यमेव भणितम्। इयं या सङ्गोष्ठी वर्तते सा अस्माकम् एका यात्रा वर्तते, गुणवत्तायाः यात्रा वर्तते, न तु अन्तिमं लक्ष्यं वर्तते। अपि च सङ्गोष्ठ्यां प्रतिभावश्रवणमपि अस्माभिः श्रुतमस्ति। तदपि वस्तुतः मित्रदृष्ट्या, यथा भवद्भिः उक्तं, मित्रदृष्ट्या तद् वस्तुतः श्रोतव्यं भवति। अतः अस्माकं या कापि न्यूनतापि अस्ति, अतः सापि अस्माभिः ज्ञातव्या भवति। अतएव वेदः अपि मित्रस्य चक्षुषा समीक्षामहे इति उपदिशति। अतः यः मित्रं भवति सः अस्माकं ये गुणाः सन्ति, ये च दोषाः सन्ति, अतः गुणान् सः इतोपि नाम कथं वर्धयितुं शक्यते तद् उपदिशति। दोषाणां कथम् अपसारणं भवेत् तदपि सः उपदिशति। अतएव तु अस्माकं मानवजीवने संस्काराः अपि धर्मशास्त्रकारैः उद्दिष्टाः सन्ति। ये नाम संस्कारोहीनां गुणावधानेन वा दोषापनयनेन वा स्यात्। अतः आजीवनम् इयं या गुणवत्ता अस्ति, गुणवत्ता संवर्धनीया भवति। ये दोषाः सन्ति ते दोषाः दूरीकर्तव्याः भवन्ति इति भवद्भिः उक्तमेव अस्ति। अतः आजीवनम् अस्माकं संस्काराः प्रचलन्ति एव। तथापि जीवनं पूर्णं भवति, तथापि एकः संस्कारः अवशिष्टः भवत्येव। अस्माकं परलोकगमनानन्तरं सः संस्कारः भवति। अतः तत्र संस्कारो नाम गुणानाम् अवधानम् अथवा दोषाणाम् अपनयनं भवति। अतः इयम् अवश्यम् इयं या सङ्गोष्ठी वर्तते सा सङ्गोष्ठी यत् लक्ष्यं स्वीकृत्य अस्माभिः सङ्गोष्ठी समायोजिता, इयं या यात्रा आरब्धा वर्तते सा यात्रा अवश्यं लक्ष्यं प्राप्स्यति। अपि च विश्वविद्यालयस्य यदस्माकं ध्येयवाक्यम् अस्ति पूर्णता गौरवाय, तद् ध्येयवाक्यम् अवश्यं तत्र प्राप्स्यति इति वयं विश्वसिमः। इदानीम् औपचारिक धन्यवादकथनस्य इदानीम् अवसरः वर्तते। अतः इदं यत् दायित्वम् अस्ति तद् अहमेव स्वीकर्तुम् इच्छामि।
यतोहि एतस्याः संगोष्ठ्याः आयोजनात् आरभ्य मम अत्र नियुक्तिः वर्तते। मयि एतत् दायित्वं दृष्ट्या मया प्राप्तम्, अतः एतत् तद्भाग्यम् अहमेव स्वीकर्तुम् इच्छामि। अतः इदानीम् एतस्मिन् सम्पूर्तिसमारोहे ये अतिथयः समागताः वर्तन्ते, माननीयः कुलपतिवर्यः प्रोफेसर् सुशान्त कुमार सेनापतिवर्यः, मुख्यातिथित्वेन डॉक्टर रवीन्द्र कुमार खांडवालावर्यः, तथैव अत्र अनुस्नातक विभागाध्यक्षाः ये अत्र समापन समारोहे अभ्यागतानां शाब्दिकं स्वागतम् आकार्षुः, तादृशः प्रोफेसर विनोद कुमार झा वर्यः, विश्वविद्यालय संचालित महाविद्यालयस्य प्राचार्यः शास्त्रपण्डितः डॉक्टर नरेंद्र कुमार पंड्या वर्यः, संयोजिका परमविदुषी डॉक्टर उमा महेश्वरी महाभागः, अत्र सर्वेषां कृते अहं संयोजकरूपेण सर्वेषां कृते प्रणामपूर्वकं कार्तज्ञं विनिवेदयामि। एवमेव धन्यतायाः ये अर्हाः सन्ति तादृशाः वस्तुतः अस्माकं भारतीय दार्शनिक अनुसंधान परिषदः ये सदस्य सचिवाः प्रोफेसर सच्चिदानंद मिश्र महाभागाः सन्ति, तेपि एतस्मिन् सन्दर्भे अस्माभिः स्मर्यन्ते। तान् प्रति अपि अहं कार्तज्ञं निवेदयामि। तैः अत्र एतस्याः संगोष्ठ्याः आयोजने अस्माकं कृते आर्थिकः सहयोगः प्रदत्तः वर्तते। तैः सह वार्ता अपि जाता, किन्तु तेषां व्यस्तता कारणात् ते स्वयमत्र आगन्तुं न शक्तवन्तः। तेषां महती इच्छा आसीत् अत्र आगमनस्य वस्तुतः प्रयोजनद्वयम्, एका हि क्रिया द्वयर्थकरी इति शाब्दिकाः यथा वदन्ति, यत्र आगमनस्य एकं तु अयमिति विदुषां परमः लाभः वर्तते संयोगात्मकः, द्वितीयः ससोमस्य भगवतः सोमनाथस्य अत्र दर्शनं भवति। अतः तेषां महती इच्छा आसीत्, किन्तु व्यस्तता कारणात् अत्र आगन्तुं न शक्तवन्तः। किन्तु एतस्मिन् सन्दर्भे अहं तान् प्रति अपि कार्तज्ञं निवेदयामि एतस्याः संगोष्ठ्याः आर्थिक साहाय्यप्रदाने। तथैव अस्माकं कार्तज्ञं वर्तते विश्वविद्यालय प्रशासनं प्रति। तत्र विशिष्य अस्माकं कुलपतिचरणः तु वर्तन्ते एव, किन्तु तथैव अस्माकं विशिष्य कार्तज्ञं वर्तते विश्वविद्यालयस्य ये प्रशासन कुशलाः कुलसचिवाः वर्तन्ते, तान् प्रति अस्माकं कार्तज्ञं वर्तते। उद्घाटनसत्रे ते अत्र आगत्य ईषद् संगोष्ठ्याः यत् स्वरूपं वर्तते, किमर्थं संगोष्ठी आयोजिता वर्तते तद्विषये ते संक्षेपेण तत्र उक्तवन्तः अपि। इदानीमपि ते अत्यन्तं कार्यव्यापृताः सन्ति, अतः आगन्तुं न शक्तवन्तः, किन्तु तैः सन्देशः प्रदत्तः। अतः एतस्मिन् सन्दर्भे ते अस्माभिः स्मर्यन्ते, अपि च तेषां कृतेपि कार्यक्रमपक्षतः संयोजकपक्षतः पुनः पुनः धन्यताविष्कृतिः क्रियते। कारणम् एकम् अस्ति, अयम् अस्माभिः इयं या संगोष्ठी आयोजिता वर्तते, एतावत् पर्यन्तम् इयं संगोष्ठी नरसिंह जी की हुंडी की जैसी है। भवन्तः अत्रैव नाम स्वराष्ट्रियाः सन्ति, सर्वे जानन्ति। अतः किमपि नास्ति, केवलम् एका चीटिका वर्तते, उपरि किमपि लिखितमस्ति, यथा चेक् भवति किल। अतः नाम तत्तु कर्गदस्य अस्ति, कर्गदस्य किं मूल्यं, तदुपरि यदि 5 रूप्यकाणि तर्हि तस्य कर्गदस्य 5 रूप्यकाणि मूल्यम् अस्ति। तदुपरि यदि 5 करोड़ इति लिखितमस्ति तर्हि तस्य तावत् मूल्यं भवति। तद्वदेव अस्माकं कृते वस्तुतः नाम संगोष्ठ्याः आयोजनविषये किञ्चित् पत्रमपि वस्तुतः आधिकारिकं पत्रमपि न प्राप्तं। तथापि भवन्तः संगोष्ठ्याः आयोजनं कुर्वन्तु। सर्वापि व्यवस्था या भवद्भिः कल्पिता वर्तते, सुचिन्तिता वर्तते, तां व्यवस्थां भवन्तः साधयन्तु। तत्र कुत्रापि न्यूनतां न कुर्वन्तु। यथा चिन्तितम् अस्ति तथैव विदुषाम् आगमनं, विदुषाम् आमन्त्रणं, सत्राणाम् आयोजनं, भोजनावासादि व्यवस्था भवन्तः कुर्वन्तु इति नाम वक्तुमपि वस्तुतः प्राशासनिकं धैर्यम् आवश्यकं भवति। अन्यथा प्रशासन दृष्ट्या तु अस्तु एतत् नास्ति, कर्गदेन किं भवति, किमपि न भवति, धनं कुत्र अस्ति। अतः प्रशासन दृष्ट्या वक्तुं शक्यते, किन्तु तथापि ते अत्यन्तं सहयोगमत्र प्रदत्तवन्तः। अतः पुनरेकवारं डॉक्टर दशरथ जादव वर्यान् प्रति, अस्माकं कुलसचिव वर्यान् प्रति अहं कार्तज्ञं निवेदयामि। तथैव अस्माकं धन्यताविष्कृतिः वर्तते। अत्र समागताः ये विविधेभ्यः विश्वविद्यालयेभ्यः
विविधेभ्यः महाविद्यालयेभ्यः ये विद्वांसः समागताः वर्तन्ते तान् विदुषः प्रति अपि अस्माकं कार्तज्ञं वर्तते। विविध नाम अत्यन्तं तेषां कार्यव्यापृतिः विविधेषु कार्येषु भवत्येव। अपि च एतदपि एकमस्ति, अत्र आगमने अपि वस्तुतः काठिन्यम् अस्ति न, व्योमयानेन अपि आगमने काठिन्यम् अस्ति। ये सुदूरात् दक्षिणात् आगताः वर्तन्ते, तिरुपति क्षेत्रात् वा पुरीक्षेत्रात् आगताः वर्तन्ते व्योमयानेन, तथापि कदाचित् आगमने 20 hours वा 24 hours तत्र अपेक्षिताः भवन्ति। तथापि तादृशं यात्राजनित कष्टं सोढ्वापि अत्र समागतः विद्वांसः, यतोहि अत्र अयं यः विषयः वर्तते, इयं या संगोष्ठी, अत्र ये नाम संगोष्ठ्याम् एवं रूपेण चर्चां कृत्वा अस्माकं अध्यापकरूपेण नाम शिक्षकरूपेण यः धर्मः वर्तते तस्य धर्मस्य परिपालनमपि कर्तव्यं वर्तते। अपि च ज्ञानस्य संक्रमणं, ज्ञानस्य प्रचारः सर्वत्र भवेत् इति धिया विविधरूपं कष्टं सोढ्वापि ये विविधाः विद्वांसः अत्र समागताः वर्तन्ते तान् सर्वान् अपि विदुषः प्रति अहम् एकतन्त्रेण कार्तज्ञं विनिवेदयामि। यतोहि उमाजी इदानीं पुनः अत्र सिद्धा वर्तते कदाचित् उत्थातुम्, अतः अहं प्रत्येकमपि विदुषः नामग्रहणं कर्तुम् इदानीम् अहं न शक्नोमि। अतः सर्वेषां विदुषां कृते विश्वविद्यालयपक्षतः, कार्यक्रमपक्षतः, मत्पक्षतः प्रणामपूर्वकं धन्यवादाः अत्र आह्वायन्ते। एवमेव अत्र उद्घाटन सत्रावसरे ये विद्वांसः समागताः वर्तन्ते, अपि च धन्यतायाः अर्हाः वर्तन्ते अस्माकं विश्वविद्यालयस्य कर्मचारिणः, प्राध्यापकाः, अपि च विश्वविद्यालयस्य ये प्राणभूताः छात्राः सन्ति ते विशिष्य धन्यतायाः अर्हाः वर्तन्ते। तान् प्रति अहं कार्तज्ञं विनिवेदयामि। तत्र नाम पञ्जीकरण व्यवस्थायां डॉक्टर जयेश कुमार मुंग्रा महोदयः, तथैव योग विभागस्य छात्राः, कार्यक्रमस्य बैनर इत्यादि निर्माण विषये डॉक्टर जिगर भट्ट महोदयः, तथैव अत्र इदानीं भवद्भिः या सज्जता दृश्यते तत्र श्रीमती अपूर्वा अग्रवाल महोदया, डॉक्टर रामकुमारी जी, एवमेव भवद्भिः यत् दिवसत्रयं यावत् सुस्वादु भोजनम् आस्वादितं तस्याः तस्य भोजनव्यवस्थायाः ये संयोजकाः आसन् तादृशाः अस्माकम् अत्यन्तं ते कदापि अधिकं न वदन्ति तादृशाः डॉक्टर मोकरिया महाभागाः अस्माभिः केवलं निवेदनं कृतं महोदय एवं रूपेण भोजनस्य व्यवस्था कारणीया वर्तते। प्रातः आरभ्य सायंपर्यन्तं तत्रैव उपविश्य सर्वेषां छात्राणां, विदुषां, अध्यापकानां, कर्मचारिणाम् अस्तु अहं भोजनस्य व्यवस्थां सम्यक् रूपेण कारयामि इति। अनन्तरं सः एक एव देवः, वस्तुतः तेषां गणे अन्यः कोऽपि नासीत्, तथापि तत्र छात्राः तु सर्वत्र अस्माकं सहायभूताः एव सन्ति। यथा अस्माकं शरीरम् अवयवी अस्ति, तर्हि अवयवानां विना, अङ्गानां विना यथा शरीरं किमपि कर्तुं न शक्नोति, तथाविधः अस्माकं छात्राः वस्तुतः अङ्गभूताः वर्तन्ते। एवमेव अत्र विदुषां यातायात व्यवस्थायां, निवास व्यवस्थायां ये कार्यं कृतवन्तः तादृशाः सन्ति डॉक्टर प्रियांक ठाकर वर्याः, शीघ्रमिति पुनः सूच्यते। अतः प्रियांक ठाकर महोदयाः तेपि बहु सुष्ठुरूपेण कार्यं कृतवन्तः। तैः सह कार्यं कर्तुम् अस्माकम् एषः प्रथमः अवसरः आसीत्, किन्तु अत्यन्तं श्रद्धया निष्ठया विश्वविद्यालयस्य एकं कार्यम् अस्ति इति धिया ते कार्यं कृतवन्तः। प्रातः आरभ्य रात्रिपर्यन्तं विदुषां गमनागमने, निवासव्यवस्थायां, यातायातव्यवस्थायां ते कार्यं कृतवन्तः। अतः तान् प्रति अपि अहं कार्तज्ञं विनिवेदयामि। अनन्तरं विशिष्य एकस्मिन् अवसरे अस्माभिः एकः, यथा खाण्डवाला महोदयेन उक्तम्, एषः नाम 11 सत्राणि आसन्, अतः एषः संयोगः अस्ति वा प्रयोगः अस्ति, तद्वत् एकः नाम तद्विषये तु अहं न जानामि, किन्तु एकः प्रयोगः अस्माभिः कृतः। तदासीत् इति विविधानां सत्राणां सञ्चालनम् अस्माकं छात्राः एव कुर्युः। अतः ये अस्माकं छात्राः सन्ति ते छात्राः एव विविधानां सत्राणाम् आयोजनं, सञ्चालनं, के आगच्छन्ति, कथं समयपालनं करणीयं, तत् सर्वविधमपि सञ्चालनं छात्राः एव कृतवन्तः। अतः तादृशाः ये छात्राः सन्ति तेषां छात्राणां कृते अनन्तरं समग्र कार्यक्रमस्य आयोजने छात्राणां महती भूमिका अस्ति। अतः सर्वान् अपि छात्रान् प्रति अहं
तत् कार्तिकीं विनिवेदयामि। अपि च अहं भगवन्तं सोमनाथं प्रार्थे यत् भवतां यः स्वाध्यायः वर्तते, यच्च प्रवचनं वर्तते तत् नित्यं तत्र वर्धेत, भवन्तः नित्यवर्धिष्णुवः भवन्तु इति भगवन्तं सोमनाथं सम्प्रार्थ्य येषां च एतस्य कार्यक्रमस्य आयोजने साहाय्यमासीत् तेषां यदि मया त्रुटिवशात् विस्मृतिवशात् यदि नामग्रहणं न कृतं तथापि तान् सर्वान् प्रति अहं कार्तिक्यं विनिवेद्य मदीय वाग्व्यापारात् अत्रैव विरमामि। एतस्य मन्ये कुलपतिवर्याणाम् अनुमतिः अस्ति तर्हि वयं पूर्णतामन्त्रेण एतस्य समापनकार्यक्रमस्य समापनं कुर्मः। मिलित्वा पूर्णतामन्त्रं वयं वदामः। ॐ